नमो नमः सर्वेभ्यो अहम् अद्य सर्वेभ्यां हार्दिकान् स्वागतं कुरु। माननीय प्राचार्य महोदय, शिक्षकगण, मम प्रणामः। भारत देशः संस्कृत भाषा देवभाषायाः जन्मस्थलः। अस्मात् एव कारणात् वयं सर्वे अद्य संस्कृत सप्ताह समारोह मानयितुम् एकत्रिता भवत्। संस्कृतं जगतः अति प्राचीना समृद्धा शास्त्रीया च भाषा वर्तते। संस्कृतं भारतस्य जगतः च भाषासु प्राचीनतमा। संस्कृता वाक् भारती सुरभारती अमरवाणी सुरवाणी गिर्वाणवाणी देववाणी देवभाषा इत्यभिः नामानि प्रसिद्धा। भारतीय भाषासु बाहुल्येन संस्कृत शब्दाः उपयुक्ता। संस्कृत वाङ्मयं विश्व वाङ्मये स्वस्य अद्वितीयं स्थानम् अलंकरोति। वेद शास्त्र पुराण इतिहास काव्य नाटक अनंत वाङ्मय रूपेण विलसन्ति एषा देववाणी। संस्कृत भाषा सर्वासु भाषासु प्राचीनतमा भाषा अस्ति। इयं भाषा अनेकाशां भाषाणां जननी मता। संस्कृत भाषामेय विश्व साहित्यस्य सर्व प्राचीन ग्रंथाः अपि च चत्वारो वेदाः सन्ति। एषां महत्त्वम् अद्यापि सर्वोपरि वर्तते। सरल भाषा संस्कृतम् सरस भाषा संस्कृतम् सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतम् मधुर भाषा संस्कृतम् मृदुल मधुर मनोहरामृत तुल्य भाषा संस्कृतम् देव भाषा संस्कृतम् वेद भाषा संस्कृतम् भेद भाव विनाशकम् खलु दिव्य भाषा संस्कृतम् काव्य मनोज्ञ भाषा संस्कृतम् शास्त्र भाषा संस्कृतम् शास्त्र भाषा संस्कृतम् शास्त्र शास्त्र प्रदर्श भारत राष्ट्र भाषा संस्कृतम् नमो नमः। प्रतिज्ञा प्रारंभ। भारतम् अस्माकं मातृभूमिः। भारतम् अस्माकं मातृभूमिः। वयं भारतीयाः। वयं भारतीयाः। सर्वे परस्परं भ्रातरः। सर्वे परस्परं भ्रातरः। अस्माकं मातृभूमिः। अस्माकं मातृभूमिः। प्राणेभ्यो अपि। प्राणेभ्यो अपि। प्रियतरा भवति। प्रियतरा भवति। अस्याः समृद्धो। अस्याः समृद्धो। विविध संस्कृते च। विविध संस्कृते च। वयं सम्मान्यामहे। वयं सम्मान्यामहे। वयं अस्याः। वयं अस्याः।
सुयोग्याः सुयोग्याः अधिकारिणो भवितुम् अधिकारिणो भवितुम् सदा प्रयत्माना भवेम सदा प्रयत्माना भवेम। वयम् अस्माकं मातापितरो वयम् अस्माकं मातापितरो गुरुजनाश्च गुरुजनाश्च सम्मानयेम सम्मानयेम। सर्वे सह सर्वे सह शिष्टतया व्यवहरेम शिष्टतया व्यवहरेम। भारतं भारतीयाश्च भारतं भारतीयाश्च विश्वासपात्रताम विश्वासपात्रताम प्रतिज्ञा कर्मह प्रतिज्ञा कर्मह तेषां एव कल्याणे तेषां एव कल्याणे समृद्धौ च समृद्धौ च अस्माकं सुखं निहितं अस्ति अस्माकं सुखं निहितं अस्ति। अस्तु अस्तु जयतु भारतं जयतु भारतं जयतु संस्कृतं।